श्रीगणेशाय नमः। पुष्पदन्त उवाच महिम्नः पारन्ते परमविदुषो यद्य सदृशी स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः अथा वाचः सर्वः स्वमतिपरिणामावधिगृणन् ममाप्येष स्तोत्रे हरणिरपवादः परिकरः अतीतः पन्थानं तव च महिमा वाङ्मनसयो रतद्यावृत्त्यायं चकितमभिधत्ते श्रुतिरपि सकस्य स्तोतव्यः कतिविधिगुणः कस्य विषयः पदे त्वरवाचीने पतति न मनः कस्य न वचः मधुस्फीता वाचः परममव्रतन्निर्मितवत् स्तवद्ब्रह्मन् किं वा गपिसुरगुरोर्विस्मयपदं मम त्वेतां वाणीं गुणकथनपुण्येन भवतः पुनामीत्यर्थेऽस्मिन् पुरमथनबुद्धिर्व्यवसिता तवैश्वर्यं यत्तत् जगदुदररक्षाप्रलयकृत त्रयी वस्तुं व्यस्तं तिसृषु गुणभिन्नासु तनुषु अभव्यानामस्मिन् वरदरमणीयामरमणीं विहन्तुं व्याक्रोशिं विदधथ इहैके जडधियः किमीह किङ्कायः सखलु किमुपायस्त्रिभुवनं किमाधारो धाता सृजति किमुपादान इति च अतर्क्यैश्वर्ये त्वय्य नवसरधुस्थो हतधियः कुतर्कोऽयं कांश्चिन् मुखरयति मोहाय जगतः अजन्मानो लोकाः किमवयववन्तोऽपि जगता मदिष्ठातारं किं भवविधिर्नादृत्य भवति अनीशो वा कुर्यात् भुवनजनने कः परिकरो यतो मन्दास्त्वां प्रत्यमरवरसंशेरत इमे त्रयी साङ्ख्यं योगः पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च रुचीनां वैचित्र्या दृजकुटिलनानापथजुषां ऋणामेको गम्यस्त्वमसि पयसा मरणव इव मोक्षः खटवाङ्गं परशुरजिनं भस्मफनिनः कपालं चेति यत् तव वरदतन्त्रोपकरणं सुरास्तां तां वृद्धिं ददति तु भवद्भुः प्रणिहिता न हि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति ध्रुवं कश्चित् सर्वं सकलमपरस्त्वद्ध्रुवमिदं परो ध्रव्याध्रव्ये जगति गगति व्यस्तविषये समस्तेऽप्येतस्मिन् पुरमथनतैर्विस्मित इव स्तुवञ्जिर्हेमित्वां न खलु ननु द्रष्टा मुखरता तवैश्वर्यं यत्नात् यदुपरि विरिञ्चिर्हरिरधः परिच्छेतुं याता वनलमनलस्कन्धवपुषः ततो भक्तिश्रद्धा भरगुरुगृणभ्यां गिरिशयत् स्वयं तस्थेताभ्यां तव किमनवृत्तिर्न फलति अयत्नादापाद्य त्रिभुवनमवैरव्यतिकरं दशास्यो यद्बाहु न भृतरनकण्डूपरवशान् शिरः पद्मश्रेणी रचितचरणाम्भोरुहबले स्थिरायास्त्वद्भक्ते श्रीपुरहरविस्फूर्जितमिदम् अमुष्यत्वसेवा समधिगतसारं भुजवनं बलात् कैलासेऽपि त्वदधिवसतौ विक्रमयतः अलभ्या पाताले प्यलसचिलतां गुष्ठशिरसि प्रतिष्ठा त्वय्यासीत् ध्रुवमुपचितो मुह्यति खलः यद्वृद्धिं सूत्राम्णो वरद परमोच्चैरपि सति मदश्चकरे बाणः परिजनविधेयस्त्रिभुवनः न तच्चितरन्तस्मिन् वरिवसितरित्वच्चरणयोर्न कस्याप्युन्नत्यै भवति शिरसत्वय्यवनतिः अकाण्डब्रह्माण्ड क्षयचकितदेवासुरकृपा विधेयस्यासीद्य स्त्रीनयनविषं संहृतवतः सकल्मा
नाशः कंठे तव न कुरुते यश्रियमहो विकारोऽपि श्लाघ्यो भुवनभयभङ्गं व्यसनिनः असिद्धार्था नैव क्वचिदपि सदेवासुरनरे निवर्तन्ते नित्यं जगति जयिनो यस्य विशिखाः सपश्यन्नीशतवा मितरसुरसाधारणभूत् स्मरत्स्मर्तव्यात्मा नैव शिशुपथ्यः परिभवः महीपादाघातात् व्रजति सहसा संशयपदं पदं विष्णोर्भ्राम्य भुजपरिघरुग्णग्रहगणं मुहूर्द्यौर्दंस्थंयात् त्यनिभृतजता ताडिततटा जगद्रक्षायै त्वं नटसि ननु वामैव विभूता वियद्व्यापीतारा गणगुणितफेनोद्गमरुचिः प्रवाहो वाराह्य पृषतलघुदृष्टशिरसि ते जगद्वीपाकारं जलधिवलयं तेन कृतमेत् त्यनेनैवोन्नेयं धृतमहिमदिव्यं तव वपुः रथः क्षोणीयन्ता शतधृतिरगेन्द्रो धनुरथो रथाङ्गे चन्द्रार्कौ रथचरणपानिश्शर इति दिदक्षोस्ते कोऽयं त्रिपुरतृणमाडम्बरविधिर्विधेयैः क्रीडन्त्यो न खलु परतन्त्राः प्रबुधियः हरिस्ते साहसरं कमलबलिमाधाय पदयोर्यदेकोने तस्मिन् निजमुदहरन् नेत्रकमलं गतो भक्त्युद्रेकः परिणतिमसौ चक्रवपुषा त्रयाणां रक्षायै त्रिपुरहर जागर्ति जगतां क्रतौ सुप्ते जाग्रत्वमसि फलयोगे क्रतुमतां क्व कर्म प्रधवस्त्वं फलति पुरुषाराधनमृते अतस्तवां सम्प्रेक्ष्य क्रतुषु फलदानप्रतिभुवं श्रुतौ श्रद्धां बधवा दृढपरिकरः कर्मसुजनः क्रियादक्षो दक्षः क्रतुपतिरधिशस्तनुभृतां मृषीणामार्त्विज्यं शरणदसदस्याः सुरगणाः क्रतुभ्रेशस्वत्तः क्रतुफलविदानव्यसनिनो ध्रुवं करतु श्रद्धा विधुरमभिचाराय हि मखाः प्रजानाथं नाथ प्रसभमभिकं स्वां दुहितरं गतं रोहितभूतां रिरमैषमृष्यस्य वपुषा धनुष्पाणेर्यातं दिवमपि सपत्राकृतममुं त्रसन्तं तेऽद्यापि त्यजति न मृगव्याधरभसः स्वलावण्याशंसा धृतधनुषमन्नायतृणवत् पुरप्लुष्टं दृष्ट्वा पुरमथनपुष्पायुधमपि यदि स्त्रैणं देवी यमनिरतदेहार्तघटनात् धवैति तवां मद्धा बत वरदमुग्धा युवतयः श्मशानेष्वा क्रीडा स्मरहरपिशाच्चाः सहचरा चिता भस्माल्लेपः स्रगपि नृकरोटी परिकरः अमङ्गल्यं शीलं तव भवतु नावैवमखिलं तथापि स्मरतॄणां वरद परमं मङ्गलमसि मनः प्रत्यक्चित्ते सविदमविधायात्तमरुतः प्रहृष्यद्रोमाणः प्रमदसलिलोत्सङ्गितदृशः यदाल्लोक्याह्लादं रुध इव निमज्जामृतमये दधत्यन्तस्तत्त्वं किमपि यमिनस्तत्किल भवान् त्वमर्कस्त्वं सोमस्त्वमसि पवनस्त्वं हुतवः त्वमापस्त्वं व्योम त्वमुदरणिरात्मात्मविति च परिच्छिन्नामेवं त्वयि परिणता बिभृतगिरं न विद्मस्तत्तत्त्वं वयमिह यत्त्वन्न भवसि त्रयीं तिसरो वृत्ति स्त्रिभुवनमथो त्रिनपि सुरा नकाराद्यैर्वर्णैर्स्त्रिभिरभिदधत्तीर्णविकृति तुरीयं ते धाम ध्वनिभिरवरुन्धानमणुभिः समस्तं व्यस्तत्वां शरणदगृणात्योमिति पदं भवः शर्वो रुदरः पशुपतिरथोग्रस्सह महास्तथा भीमेशाना विति यदभिधान्नाष्टकमिदम् अमुष्मिन् प्रत्येकं
प्रविचरति देवश्रुतिरपि प्रियायास्मै धाम्ने प्रविहिति नमस्योऽस्मि भवते नमो नेदिष्ठाय प्रियदवदविष्ठाय च नमो नमः क्षोदिष्ठाय स्मरहरमहिष्ठाय च नमः नमो वरशिष्ठाय त्रिनयनयविष्ठाय च नमो नमः सर्वस्मै ते तददिमिति शरवाय च नमः बहलरजसे विश्वोत्पत्तौ भवाय नमो नमः प्रबलतमसे तत्संहरे हराय नमो नमः जनसुखकृते सत्तौ दृक्तौ मृडाय नमो नमः ब्रह्मसि पदे निःश्रियै गुण्यै शिवाय नमो नमः कृशपरिणति चेतः क्लेशवश्यं क्वचेदं क्वच तव गुणसीमोल्लङ्घिनी शश्ववृद्धिः इति चकितममन्दीकृत्य मां भक्तिराधात् वरदचरणयोस्ते वाक्यपुष्पोपहारम् असितगिरिसमं स्यात् कज्जलं सिन्धुपात्रे सुरतरवरुशाखा लेखनी पत्रमूर्वी लिखित यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानामीशपारं न याति असुरसुरमुनीन्द्रैरर्चितस्येन्दुमौलैर्ग्रथितगुणमहिम्नो निर्गुणस्येश्वरस्य सकलगणवरिष्ठः पुष्पदन्ताभिधानो रुचिरमलगवृत्तैस्तोत्रमेतच्चकार अहर अहरनवद्यं धूर्जटे स्तोत्रमेतत् पठति परमभक्त्या शुद्धचित्तः पुमान्यः स भवति शिवलोके रुद्रतुल्यस्तथात्र प्रचुरतरधनायुः पुत्रवान् कीर्तिमांश्च महेशान्नापरो देवो महिम्नो नापरा स्तुतिः अघोरान्नापरो मन्त्रो नास्ति तत्त्वं गुरोः परम् दीक्षादानं तपस्तीर्थं ज्ञानं यागादिका क्रियाः महिम्नस्तव पाठस्य कलां नार्हन्ति षोडशीं कुसुमदशननामा सर्वगन्धर्वराज शशिधरवरमौलैर्देवदेवस्य दासः सगुरुनिजमहिम्नो भ्रष्ट एवास्य रोषात् सवनमिदमकार्षिद्दिव्यदिव्यं महिम्नः सर्वरमुनिपूज्यं स्वर्गमोक्षैकहेतुं पठति यदि मनुष्यः प्राञ्जलिर्नान्यचेताः व्रजति शिवसमीपं किन्नरैस्तूयमानः स्तवनमिदमोघं पुष्पदन्तप्रणीतं श्रीपुष्पदन्तमुखपङ्कजनिर्गतेन स्तोत्रेण किल्बिषहरेण हरप्रियेण कण्ठस्थितेन पठितेन समाहितेन सुप्रणीतो भवति भूतपतिर्महेशः इत्येषा वाङ्मयी पूजा श्रीमच्छङ्करपादयोः अर्पिता तेन देवेश प्रीयतां मे सदाशिवः तव तत्त्वं न जानामि कीदृशोऽसि महेश्वर यादृशोऽसि महादेव तादृशाय नमो नमः एककालं द्विकालं वा त्रिकालं यः पठेन्नरः सर्वपापविनिर्मुक्तः शिवलोके महीयते श्रीपुष्पदन्तविरचितं शिवमहिम्नस्तोत्रं श्रीसाम्ब सदाशिवार्पणमस्तु शुभं भवतु।